आदिचिति सूत्रेण आ ऐ औ इति वर्णानां वृद्धि संज्ञा भवति तथा वृद्धिरेचि इति सूत्रेण अवर्णात् एचि परे वृद्धि एकादेशः भवति। वृद्धिरेचि इदं सूत्रम् आद्गुणः इति सूत्रस्य अपवादभूतं सूत्रं वर्तते। अस्मिन् सूत्रे अपवादशब्दः समागतः। तर्हि कः अपवादः भवति? तो यस्य सूत्रस्य अवश्य प्राप्तौ यद् अपरं सूत्रम् आरभ्यते स तस्य अपवादः भवति। इति दृष्ट्या वृद्धिरेचि इति सूत्रम् आद्गुणः इति सूत्रस्य अपवादसूत्रं वर्तते। अस्य उदाहरणानि कृष्ण एकत्वम् अत्र अकार एकारयोः उभयोः स्थाने वृद्धिरूपी एकादेशे ऐ इति कृते कृष्णैकत्वम् इति रूपं सिद्ध्यति। गङ्गाौघ इत्यस्य गङ्गौघ इति रूपं सिद्ध्यति। देव ऐश्वर्यम् इत्यत्र देवैश्वर्यं कृष्णौत्कण्ठ्यम् एतानि रूपाणि सिद्ध्यन्ति। ततः परम अस्माभिः सवर्ण दीर्घ संधि विषये पठितम्। अकः सवर्णे अचि परे दीर्घ सवर्ण दीर्घ एकादेशः भवति। सवर्ण इत्युक्ते यथा अवर्णात् परे अवर्णः स्यात् तदा उभयोः स्थाने आ इति वर्णः भवति द्विमात्रिकः। तथैव इकार इकारयोः स्थाने दीर्घ इकारः भवति। उवर्णात् यदा उवर्णः परे वर्तते तदा दीर्घ उकारः भवति। रिवर्णात् रिवर्णः परे अस्ति चेत् उभयोः स्थाने दीर्घ ऋकारादेशः भवति। ऋकारस्य उदाहरणानि न्यूनानि सन्ति, अतः मया नैव उच्यते। अग्रे गच्छामः, उदाहरणानि पश्यामः। दैत्य अरि अत्र अवर्णात् परे अवर्णः अस्ति, अतः उभयोः अवर्णयोः स्थाने दीर्घ आ इति वर्णः भवति। तेन वर्णसम्मेलने कृते दैत्यारिः इति रूपम्। अत्र आद्गुणः इति सूत्रस्य प्राप्तिः आसीत्। इतः पूर्वं तं सूत्रं बाधित्वा अत्र सवर्णदीर्घः। श्री ईशः इत्यत्र इको यणचि इति सूत्रस्य प्राप्ति तं सूत्रं प्रबाध्य अकः सवर्णे दीर्घ इति सूत्रेण उभयोः ईकारयोः स्थाने एकः एकादेशः सवर्ण दीर्घरूपेण अत्र कृतः। तेन श्रीशः इति रूपम्। विष्णु उदयः इत्यत्र उवर्णात् परे उवर्णः वर्तते, अतः अत्रापि इको यणचि इति सूत्रस्य प्राप्तिः आसीत्। तेन सूत्रेण अत्र यण् स्यात्, किन्तु अकः सवर्णे दीर्घ इति सूत्रं तस्य सूत्रस्य अपवादसूत्रं वर्तते। तेन उभयोः उकारयोः स्थाने एकः दीर्घः उकारः जातः। तेन विष्णुदयः इति रूपं सिद्ध्यति। तथैव होत्रि ऋकारः अत्र ऋवर्णात् परे ऋवर्णः वर्तते, अतः अकः सवर्णे इति सूत्रस्य स्थितिः अत्र। यद्यपि इको यणचि इति सूत्रेण यणः प्राप्तिः आसीत्, किन्तु इदं सूत्रम् इको यणचि इति सूत्रस्य अपवादसूत्रं वर्तते। तेन उभयोः ऋकारयोः स्थाने दीर्घ ऋकारः जातः। दीर्घ ऋकार मध्ये दीर्घ ऋकारस्य सिंबल चिह्न कथं भवति? द्विवारम् एवं रूपेण ऋकारस्य चिह्नं भवति। तो एवं रूपेण अस्माभिः पठितं दीर्घसन्धि विषये। अतः परं वृद्धिसन्धि विषये पठामः। वृद्धिसन्धि वृद्धिरेचि इति सूत्रेण भवति। तो सः वृद्धिसन्धेः एकः नियमः वर्तते। वृद्धिसन्धेः अपरः नियमः द्वितीयः नियमः वर्तते एते धत्युठुषु इति सूत्रम्। अस्माभिः सामान्येन एते धत्युठुषु इति सूत्रमपि पठितं। तत्र किमस्ति? आदौ सूत्रार्थः स्मरणीयः। सूत्रार्थे कानि तत्त्वानि सन्ति पश्यन्तु। अवर्णादेजाद्यो रेत्ये धत्यो रूढि च परे वृद्धिरेकादेशः स्यात् इति वरदराजाचार्येण लघुसिद्धान्तकौमुद्याः वृत्तौ लिखितं वर्तते। अस्य सूत्रस्य सरलार्थः कथं भवति इति मया अत्र लिखितं। पश्यतु, अवर्णात् एजादौ इणधातौ परे अवर्णः पूर्वं स्यात्, अवर्णात् परे इणधातु भवेत्। कः धातु? तो इणधातुः एजादि स्यात्। एजादि इत्युक्ते एच् प्रत्याहारस्य कोऽपि वर्णः। एच् प्रत्याहारे कति वर्णाः आगच्छन्ति? ए ओ ऐ औ। तो एच् प्रत्याहारस्य कोऽपि वर्णः
आदौ स्यात् एतादृशं रूपम इण धातोः भवेत् तदा वृद्धि एकादेशः। अस्य उदाहरणं पश्यतु। उप एति अवर्णात्, उप इत्यत्र पकार मध्ये अकारः अवर्णः वर्तते, अवर्णात् परे एति घटकः एकारः वर्तते। हैं? यद्यपि वृद्धिरेचि इत्यने नैव वृद्धिसन्धेः प्राप्तिः अत्र वृद्धिः स्यात् वृद्धिरेचि इत्यनेन। एते धत्युठुषु इति सूत्रस्य आरम्भः किमर्थः इति अस्माभिः ह्यः पठितं यत् अत्र तु वृद्धिरेचि इति सूत्रेण एव वृद्धिः स्यात्, एते धत्युठुषु इति सूत्रस्य अत्र आवश्यकता नास्ति इति एका शङ्का कृता अस्मिन् विषये। स्मरति न वा? अस्य उत्तरम् अहं पश्चात् दास्यामि यदि भवद्भिः अन्वेषणं न कृतं स्यात् तदा। अन्यथा तु अहम् उक्तवान् यत् अन्वेषणं करोतु, यत् अत्र तु वृद्धिरेचि इति सूत्रेण एव वृद्धिः भविष्यति, तो एते धत्युठुषु इति सूत्रस्य आरम्भस्य आवश्यकता नास्ति। अस्तु, इदानीं रूपसिद्धिः कथं भवति इति पश्यतु। अवर्णात् एजादौ इण धातौ परे एति इति इण धातोः रूपं वर्तते। यथा भूधातु एद धातुः भवति तथैव एति इति इण धातुः अस्ति। अत्र इण धातुः कीदृशः स्यात्? एजादिः स्यात्। तो एति इत्यत्र इण धातुः एजादि वर्तते। एजादि इत्युक्ते एकारः आदौ वर्तते, तेन इण धातुः अत्र एजादि। तो अवर्णात् एजादिः इण धातुः अत्र अस्ति वर्तते। तो अवर्णात् एजादौ इण धातौ परे पूर्वपरयोः उभयोः स्थाने वृद्धि एकादेशः भवति। वृद्धि एकादेशे कृते सति अकार एकारयोः स्थाने अकारस्य उच्चारणं स्थानं कण्ठः, एकारस्य कण्ठतालु, कण्ठतालु समानम् उच्चारणं स्थानं वृद्धिसंज्ञकेषु ऐ औ इति वृद्धिसंज्ञकेषु वर्णेषु ऐकारस्य कण्ठतालुः उच्चारणस्थानं वर्तते। अतः अकार एकार उभयोः स्थाने ऐकारः भवति वृद्धि एकादेश रूपेण। तेन उप ऐति वर्णसम्मेलने कृते उपैति इति रूपं सिद्ध्यति। धनप्रसादः अवगच्छति भवान्? उपैति इति रूपं अस्य सूत्रस्य द्वितीयं वाक्यं पश्यतु। अवर्णात् एजादौ एध धातौ परे, क्योंकि एत्ये धत्योः इति वृत्तिमध्ये लिखितम्। एत्ये धत्योः इत्युक्ते एति एधत्योः। तो अवर्णात् एजादौ एध धातौ परे। अत्र पश्यतु उप एधते, अत्र उप पकारोत्तरवर्त्यकारः वर्तते, ततः परम् एजादि एध धातु वर्तते। यतोहि एधते इति रूपम् एध धातोः रूपं वर्तते। तो एजादि एध धातु अस्ति, अतः पूर्वपरयोः अकार एकारयोः स्थाने ऐकार इति वृद्धिरूपेण अस्माभिः वृद्धि एकादेशः कृतः। तेन उपैधते इति रूपस्य सिद्धिः। अग्रे आगच्छतु। अस्य सूत्रस्य तृतीयं वाक्यं वर्तते अवर्णात् ऊठि च परे पूर्वपरयोः वृद्धि एकादेशः स्यात्। अवर्णात् ऊठि परे, ऊठ् इति कश्चन प्रत्ययः अस्ति। इदानीं श्रद्धायुक्तमनसा भवन्तः तावत् इदम् अवगच्छन्तु यत् ऊहः इति ऊठ प्रत्ययेन निष्पन्नं वर्तते। ऊह इत्यत्र यः उकारः दृश्यते सः उकारः ऊठ इत्यस्य उकारः अस्ति। अवगतम्? अस्तु, तर्हि पृष्ठ ऊह अकार उकार, अत्र वस्तुतः आद्गुण इति सूत्रस्य प्राप्ति वर्तते। तं सूत्रं प्रवाद्य एते धत्युठुषु इति सूत्रं प्रवर्तते। तो अत्र अकार उकार उभयोः स्थाने औकारः वृद्धिरूपेण भवति। यतोहि अकारस्य कण्ठोच्चारणस्थानम् उकारस्य ओष्ठ उकारस्य उपपद्मानीयानाम् ओष्ठ उच्चारणस्थानं वर्तते। तो कंठ ओष्ठ है ना इति उभे उच्चारण स्थाने कस्य वर्तेते? औकारस्य। यतोहि ओदौतोः
कंठोष्ठम कंठतालु नहीं, एदयितो हो कंठतालु ओदौतो। तो कंठोच्चारण स्थानम अकारस्य, ओष्ठोच्चारण स्थानम उकारस्य और कंठोष्ठोच्चारणम स्थानम वर्तते औकारस्य। अतः उभयो स्थाने कंठोष्ठ उच्चारण स्थानीय औ वर्णः आगच्छति, तेन पृष्ठौः इति रूपस्य सिद्धिः। इदानीं प्रश्नः भवति, अत्र सूत्रमध्ये पश्यतु किमस्ति। एजादौ इण धातु, एजादौ एध धातु, एजादि इति विशेषणम् इण धातोः अपि वर्तते, एजादौ इति विशेषणम् एध धातोः अपि वर्तते। ऊठ इत्यत्र एजादि इति विशेषणं नास्ति। ध्यान दो बच्चा, यहाँ पर अवर्ण से एजादि यह जो विशेषण दिया, एजादि इण धातु में विशेषण दिया और एध धातु में दिया। अवर्ण से एजादि इण होना चाहिए, एजादि यदि क्या होगा, इण धातु होगा एजादि न हुआ, एध धातु हुआ पर एजादि न हुआ, तब वृद्ध रेचि सूत्र, तब ये ऐत्य धत्ति उठसु ये सूत्र नहीं लगेगा। धन प्रसाद जी, अमित समझ रहे हो? तो तब ये सूत्र नहीं लगेगा। तो अब देखो, क्या ऐसा भी हो सकता है कि इण धातु एजादी न रहे, एद धातु एजादी न रहे? कहा कि बिल्कुल संभव है। कि कैसे? उदाहरण दिया सबसे पहले, ये दो उदाहरण है, माँ भवान प्रेदिधत। माँ भवान प्रेदिधत में क्या है? संधि यहीं पर है, प्र प्लस इदिधत। इदिधत को अभी आप श्रद्धा भक्ति से समझे रहो, ये एद धातु का रूप है। किसका रूप है? एद धातु का तो है, पर यहाँ पर जो एद धातु है वो एजादी नहीं है, क्योंकि एच प्रत्याहार में तो निखिल ए ओ ऐ औ चार ही वर्ण आते हैं, ये ई तो आता नहीं है, समझे? ये ई आता नहीं है, तो ये वो क्या एद धातु तो है, किंतु एजादी जो है एद नहीं है ये। तो इसलिए माँ भवान प्रेदिधत में क्या नहीं हुआ? वृद्धि नहीं हुई। अ और ई इन दोनों के स्थान पर वृद्धि नहीं हुई, बल्कि आद्गुणा सूत्र से सामान्य न गुण हो गया और प्र इदिधत का बना दिया प्रेदिधत। अच्छा, ये तो इधर रह गया। उप प्लस इतः, इतः को समझ लो, ये इण धातु का रूप है, इसे पहले मुझे बताना चाहिए था। ये किसका रूप है? पर ये एजादी नहीं है। ये वाला जो रूप है उसके एच प्रत्याहार का वर्ण आदि में, क्योंकि इसके रूप ऐसे चलते हैं कुछ, एति इतः यंति। तो एति तो एजादी होता है एक वचन का, इतः ये तो पठती पठता पढ़ते हो ना, ये वैसे ही रूप है कुछ निखिल। तो एति तो एजादी है, द्विवचन का रूप एजादी नहीं है इतः, तो ये इण है किंतु एजादी नहीं है। तो इसलिए यदि यहाँ एजादी विशेषण एति और एधति का नहीं देते तो उपेतः और प्रेदिधत इन दोनों स्थानों पर वृद्धि होने लगती। एजादी विशेषण देने से क्या होता है कि यहाँ पर इण धातु है, एजादी नहीं है, एत्य धत्युच्छु से वृद्धि नहीं हुई, अपितु आद्गुणः सूत्र से दोनों के स्थान पर एकार रूपी गुण करने पर उपेतः रूप सिद्ध हो जाएगा। समझ में आया बच्चा? क्या रूप बनेगा? उपेतः। इसलिए एजादी विशेषण सार्थक हैं। अच्छा, फिर मुझे बताओ, इस सूत्र में जो एजादी विशेषण है वो किस किस का है? बोलो। एण और एध का बताया ना। एजाद्यो हो एत्येधत्यो हो, एजादी विशेषण एति और एधति का है। समझा? तो फिर से बताओ, एजादी विशेषण किस किस का है? इण और एत धातु का। इसलिए एजादी इण धातु परे हो और एजादी एध धातु परे हो। ऊठ का विशेषण, समझ गए? इसलिए हमने इस तरीके से इसको लिखा है अर्थ को, क्योंकि ऊठ तो कभी भी एजादी हो नहीं सकता, असंभव है, असंभव है। समझ गए ना? क्योंकि ऊ तो कभी इसमें संभव ही नहीं हो सकता है वो चीज। मैंने इसको प्रश्न को संस्कृत में भी नीचे लिख दिया है, इसे समझ लेना बच्चा, ठीक है ऋतुराम? तो वार्तिकों को अब कल पढ़ाएं? ठीक है, तब तो वार्तिक कल पढ़ाते हैं, कल मिलते हैं। महादेव।